पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। शान्ति शान्ति शान्ति। Yes. कारकवर्गः कारकवर्गे इदानीं पर्यन्तं वयं द्वितीया विभक्तेः विवरणं चलति। तत्र कर्मकारकविधायकसूत्राणां विषये नियमानां विषये अस्माकं चर्चा चलति। तत्र वयं कर्तुरीप्सिततमं कर्म तथा युक्तं च अनीप्सितम् अकथितं च तदनन्तरं गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्ता सणौ इति सूत्रपर्यन्तम् अस्माकं विवरणं जातम्। तत्र कानिचन वार्तिकानि विशेषनियमाः अपि अस्माभिः दृष्टाः। एवमस्ति, तत्र केचन नियमाः, तस्मिन् विषये वयं पुनरपि एकवारं दृष्ट्वा वयम् अग्रे गच्छामः। तत्र उक्तवान्, भवन्तः स्मरेयुः, एवमस्ति, एतावत्पर्यन्तं वयं दृष्टवन्तः बालः शब्दायते जल्पति प्रभृतीनाम् उपसंख्यानम् इत्यादि वयं दृष्टवन्तः। तर्हि तत्र एवमस्ति, वार्तिकानि एतानि नीवह्योर्न, तदपि अस्माभिः उक्तं। नीवह्योर्न, नी धातु अनन्तरं वह् धातोः प्रयोगे अन्यन्तकर्ता ण्यन्ते कर्म न भवति इति उक्तम्। एतदपि अस्ति। आदिखाद्योर्न, अद् धातु अनन्तरं खाद् धातु, एतदपि मया गतसप्ताहे प्रतिपादितं। भक्षेरहिंसार्थस्य न इत्यपि प्रतिपादितम्। अहिंसार्थकस्य भक्षधातोः किं न भवति, तत्र कर्तरि तत्र अन्यन्तकर्ता ण्यन्ते कर्म न भवति इत्यपि उक्तं। निषेधः शब्दायतेर्न इत्यपि उक्तं। पुनः तत्र एवमस्ति, नियन्तृकर्तृकवह् धातु, नियन्तृकर्तृकवह् धातु हिंसार्थकभक्षधातुं वर्जयित्वा नयति, वहति, अस्ति, खादति, भक्षयति इत्यादिषु तत्र किं भवति, एतेषां प्रयोगे भक्षयति इत्येतेषां प्रयोज्यकर्ता तत्र प्रयोजककर्तुः क्रियां प्रति कर्म न भवति इति वार्तिकानाम् अर्थः। सामान्यमस्ति। तत्र एकः निषेधः अस्ति, हिंसार्थकभक्षधातु, यदि भक्षधातु हिंसार्थकमस्ति, यदा सस्यं खादति बलिवर्धः इति तत्र एकम् उदाहरणम् अस्माभिः दृष्टमासीत्। तर्हि तत्र एवं नास्ति, कारणं तत्र हिंसार्थकभक्षधातुः अस्ति, तत्र कर्तरि अन्यन्तकर्ता ण्यन्ते कर्म भवति। नियन्त्रकर्तृकस्य वह् धातोः विषयेपि एवमस्ति। नियन्त्रकर्तृकस्य वह् धातोः इत्युक्ते तत्र एवमस्ति, यदा यः कोऽपि नियन्त्रणं करोति, यदा वृषभेण भारं नाययति इत्यादि प्रयोगः भवति। यदा कोऽपि देवदत्तः वृषभेण तत्र भारं, तत्र वृषभशब्दस्य वृषभः भारं वहति, वृषभः भारं नयति अथवा वहति, तत्र वृषभः भारं वहति, देवदत्तः वृषभेण भारं वाहयति इति प्रयोगः भवति। तत्र अन्यन्तकर्ता ण्यन्ते कर्म भवति। तत्र एवमेव वृषभं तत्र वाहयति। नियन्त्रकर्तृकवहेरनिषेधः इति अस्ति। तत्र तत्र एतद् भवति, किं भवति, अन्यन्तकर्ता ण्यन्ते कर्म भवति। तर्हि तेन कारणेन नियन्त्रकर्तृकवह् धातुं
हिंसार्थक भक्षधातुं च वर्जयित्वा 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 तत्र किं भवति अन्यत्र सर्वत्र नयति वहति अत्ति खादति भक्षयति इत्यादिषु प्रयोगेषु क्रियां प्रति कर्म न भवति इति वार्तिकं निषेधः अस्ति अर्थात् किञ्चित् भिन्नमस्ति। तदनन्तरं पुनः अग्रे वयं गच्छामः। नयति वहति इत्यनयोः गत्यर्थकत्वात् अत्ति खादति भक्षयति इत्येतेषां भक्षणार्थकत्वात् पुनः तत्र शब्दायते इत्यस्य अकर्मकत्वात् प्रयोज्यकर्तुः गतिबुद्धि इति सूत्रेण प्राप्तं कर्मत्वम् एतैः वार्तिकैः निषिध्यते इति तद् मया इदानीम् उक्तम्। अर्थात् तत्र सर्वत्र किं भवितुमर्हति, तत्र गतिबुद्धि इति सूत्रेण कर्मत्वं प्राप्तुं शक्नोति, अन्यन्तकर्ता अन्यन्ते कर्म भवति, तस्य निषेधः एतैः वार्तिकैः क्रियते इति सामान्यतः अवगन्तव्यम्। एतस्य विस्तृतरूपेण विवरणं वैयाकरणसिद्धान्तकौमुद्याम् अस्ति। अत्र तु केवलं सामान्यविवरणम् अस्माभिः इदानीं दृष्टं। इदानीं तत्र सूत्रे नास्ति, परन्तु तदेव तत्र एतस्य उदाहरणानि तत्र पश्यतु। भृत्यः भारं वहति, भृत्यः भारं वहति नयति, स्वामी भृत्येन भारं वाहयति नाययति। तत्र वह धातोः प्रयोगे अन्यन्तकर्ता अन्यन्ते कर्म न भवति, तस्य उदाहरणम् एतत्। नीवह्योर्न इत्यस्य उदाहरणम् एतत्। तदनन्तरं पश्यतु, अत्र प्रथमवाक्ये भृत्यः प्रयोज्यकर्ता, द्वितीयवाक्ये स्वामी प्रयोजककर्ता, वह धातोः नी धातोः च प्रयोगात् प्रयोज्यकर्तुः स्वाहा प्रेरणक्रियां प्रति प्रयोज्यकर्ता भृत्यः कर्म न भवति नीवह्योर्न इति वार्तिकेन। तदिदानीम् अस्माभिः उक्तं कर्मत्वाभावादेव प्रयोज्यकर्तुः द्वितीयापि न, किन्तु प्रयोज्यकर्तुः कर्तृत्वस्य सद्भावात् कर्तृकरणयोस्तृतीय इति तृतीयैव। तदा भृत्येन इति तत्र अर्थात् वस्तुतः अत्र कर्तृद्वयं भवति। स्वामी अपि कर्ता अस्ति, भृत्यः अपि कर्ता अस्ति। स्वामी प्रयोजककर्ता, भृत्यः प्रयोज्यकर्ता इति अस्ति। भृत्यः प्रयोज्यकर्ता इति भवति। एतत् इदानीं वयं पूर्वं दृष्टवन्तः, तदेव अस्ति। तदनन्तरं पुनः अग्रे वयं गच्छामः। एतत् पश्यतु, बालः अन्नं खादति, अत्ति भक्षयति। अत्र पश्यतु, अहिंसार्थः अस्ति। बालः अन्नं खादति इत्यत्र हिंसा नास्ति, बालः अन्नं खादति इति स्वाभाविकं। तर्हि तत्र भक्षेर अहिंसार्थस्य न इति उक्तं। भक्षेः अहिंसार्थस्य न इत्युक्ते अन्यन्तकर्ता न्यन्ते कर्म न भवति। पश्यतु, अत्र बालः अन्नं खादति इत्यत्र बालः कर्ता, तदा माता बालेन अन्नं खादयति इत्यत्र माता प्रयोजककर्त्री, तत्र बालः प्रयोज्यकर्ता अन्नं खादयति। वस्तुतः खादति इति भोजनार्थकः शब्दः। भोजनार्थकः शब्दः भवति चेत् अत्र वस्तुतः कर्म भवितुमर्हति। गतिबुद्धि प्रत्यवसानार्थः अत्र अस्ति। प्रत्यवसानं नाम भक्षणं, प्रत्यवसानार्थः अत्र अस्ति। तथापि अत्र निषेधः, अर्थात् तत्र भक्षेर अहिंसार्थस्य न, अत्र कर्मत्वं न भवति, कर्ता एव भवति। तदेव इदानीं तस्य उदाहरणम् एतत्। शब्दायतेर्न इति वार्तिकं। बालः शब्दायते, अकर्मकप्रयोगः। माता बालेन शब्दापयति इति प्रयोगः। माता बालेन शब्दापयति इति अस्ति। शब्दं कारयति इत्यर्थः। तत्र बालः शब्दायते, माता बालेन शब्दापयति इति प्रयोगः। तर्हि अत्रापि एवमेव बालः एतत् न भवति। पश्यतु, अत्र उभयत्रापि बालः प्रयोज्यकर्ता, माता प्रयोजककर्त्री। आदिखाद्योर्न भक्षेरहिंसार्थस्य न इति प्रयोज्यकर्तुः बालस्य कर्मत्व निषेधः। अतः न द्वितीया
प्रयोज्यकर्तुः कर्तृत्वस्य सद्भावात् कर्तृकरणयोः तृतीया एव। अत्रापि बालेन इति कर्तृकरणयोः तृतीया, तदनन्तरं कर्तृकरणयोः तृतीया इति तत्र तृतीया विभक्ति भवति। तदन अत्रापि माता माता बालेन इत्यत्रापि कर्तृ। तर्हि अत्र प्रयोजककर्त्री माता, प्रयोज्यकर्ता बालः इति भवति। एतस्य प्रयोज्यकर्ता इति भवति। अर्थात् एतादृशप्रयोगेषु एतस्य कर्तुः नाम प्रयोज्यकर्ता इति अस्ति। तत्र एव अस्ति। तर्हि अग्रे गच्छामः। वयं किञ्चित् एतत् गतसप्ताहस्य किञ्चित् अवशिष्टविषयः आसीत् एषः, तेन किञ्चित् विवरणं पश्यामः इदानीं। तत्र एकः प्रयोगः अस्ति। तत्र कर्मकरः कटं करोति इति प्रयोगः। कर्मकरः कटं करोति। स्वामी कर्मकरेण कटं कारयति इत्यपि प्रयोगः अस्ति। स्वामी कर्मकरं कटं कारयति इत्यपि प्रयोगः अस्ति। अर्थात् अत्र कृ धातोः प्रयोगः अस्ति। कस्य प्रयोगः? कृ धातोः प्रयोगः अस्ति। कृ धातोः प्रयोगे वैकल्पिकः अयं नियमः। अर्थात् अन्यन्तकर्तुः ण्यन्तप्रयोगे कर्म विकल्पेन भवति। अत्र पश्यतु, उभयतापि रूपाणि सन्ति। प्रयोगः अस्ति स्वामी कर्मकरः कटं करोति इति स्पष्टं। तर्हि स्वामी, इदानीम् अत्र स्वामी प्रयोजककर्ता, प्रयोज्यकर्ता कर्मकरः। तर्हि प्रयोज्यकर्ता कर्मणि अपि भवति, कर्तरि अपि भवति। पश्यतु, अत्र कर्तरि प्रयोज्यकर्ता तृतीया। स्वामी कर्मकरेण कटं कारयति। द्वितीयं तु पश्यतु, स्वामी कर्मकरं कटं कारयति इत्युक्ते द्विधा अपि रूपाणि भवन्ति। अर्थात् तत्र वैकल्पिकनियमः, विकल्पविधिः अस्ति। एवमेव हृ धातोः प्रयोगे अपि भवति। हृ धातोः प्रयोगे अपि एवं भवति। देवदत्तः जलं हरति। पिता देवदत्तेन जलं हारयति। उपश्यतु, अत्र तृतीया कर्तृ प्रयोजकर्ता, अत्र विकल्पेन कर्म। पिता देवदत्तं जलं हारयति इति उभयतापि प्रयोगः भवति। एषः कश्चन विशेषनियमः। तस्य कृते एकं सूत्रमस्ति। किं सूत्रमस्ति? पश्यतु, अत्र कृक्रोरन्यतरस्याम् इति सूत्रमस्ति। कृक्रोः अन्यतरस्यां। शास्त्रे अन्यतरस्याम् इत्युक्ते विकल्पेन इत्यर्थः। वैकल्पिकः नियमः। वैकल्पिकः either or इति वदति खलु। यदा वैकल्पिकः नियमः एवमपि प्रयोक्तुं शक्यते, एवमपि प्रयोक्तुं शक्यते इति अन्यतरस्याम् इति। कृक्रोः अणौ यः कर्ता सः नौ वा कर्म स्यात् इति तस्य सूत्रस्य अर्थः। किमस्ति? कृक्रोः इत्युक्ते कृ धातोः च प्रयोगे यः कर्ता सः नौ वा कर्म स्यात्। अणौ यः कर्ता, अन्यन्ते यः कर्ता भवति सः नौ वा कर्म स्यात्। वा कर्म स्यात् इत्युक्ते विकल्पेन कर्म स्यात् इत्यर्थः। विकल्पेन कर्म भवति। तर्हि हरति करोति इत्यनयोः प्रयोज्यकर्ता हरति करोति इत्यनयोः प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति विकल्पेन कर्म भवति। विकल्पेन कर्म भवति इत्यर्थः। वैकल्पिकविधिः, विकल्पविधिः अस्ति अत्र। विकल्पेन भवति, तस्मात् उभयतापि रूपाणि भवन्ति। कथं? तत्र यदा पश्यतु, स्वामी कर्मकरेण कटं कारयति इत्यपि रूपमस्ति। स्वामी कर्मकरं कटं कारयति इत्यपि रूपमस्ति। उभयतापि तत्र भवितुम् अर्हति। एवं तत्र नियमः। एवं तत्र उभयतापि तस्य प्रयोगः भवति इति एतस्य वैशिष्ट्यम्। तर्हि वयम् अग्रे गच्छामः। तदनन्तरं पुनः एवम् अस्ति। एतत् स्पष्टमस्ति। इदानीं पश्यतु, कर्मकरः
कटं करोति तदेव पूर्वोक्तं सः विषयः तस्य विवरणं स्वामी कर्मकरेण कटं कारयति स्वामी कर्मकरं कटं कारयति उभयतापि अस्ति अर्थात् कर्मकरेण इत्यपि अस्ति कर्मकरम् इत्यपि भवति अर्थात् विकल्पेन कर्म भवति चेत् स्वामी कर्मकरं कटं कारयति यदि कर्म न भवति चेत् स्वामी कर्मकरेण कटं कारयति इति कर्तृत्वम् इति उभयता अत्र केवलम् एतस्य विवरणमस्ति कर्मकरः कटं करोति स्वामी कर्मकरेण कटं कारयति स्वामी कर्मकरं कटं कारयति अत्र प्रथमवाक्ये प्रयोज्यकर्ता कर्मकरः स्पष्टं कर्मकरः इति प्रयोज्यकर्ता द्वितीयवाक्ये प्रयोजककर्ता स्वामी कृधातोः प्रयोगात् किं भवति प्रयोजककर्तुः प्रेरणक्रियां प्रति इत्युक्ते कारयति इति प्रेरणक्रियां प्रति प्रयोज्यकर्तुः कर्मकरस्य कर्मत्वाभावे द्वितीया न भवति यदि कर्मत्वं न भवति तर्हि द्वितीया न भवति अपि तु तस्मिन् कर्तृत्वस्य तत्र किं भवति कर्तृत्वस्य सद्भावात् कर्तृत्वमस्ति एव कर्तृत्वमस्ति इति कृत्वा कर्तृकरणयोस्तृतीया इति तृतीया एव तृतीयवाक्येपि एवमेव प्रयोजककर्ता स्वामी एव कृधातोः प्रयोगात् प्रयोजककर्तुः स्वामिनः प्रेरणक्रियां प्रति प्रयोज्यकर्ता कर्म भवति यत्र कर्म भवति तत्र तु कटस्तु कर्तुरीप्सितमं कर्म इत्यनेन कर्मसंज्ञा प्राप्नोति ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण भवति द्वितीया तु तत्रैव भवति द्वितीया विधायकसूत्रं तु एकमेव अस्ति तद्वयं जानीमः तत्र भिन्नता नास्ति एकमेव सूत्रमस्ति अन्यत्र भेदः अस्ति रैट् इदानीं वयम् अग्रे गच्छामः एतावत् तस्य विवरणमस्ति इदानीं देवदत्तः जलं हरति इत्यस्य उदाहरणं पश्यतु अत्रापि एवमेव सेम् कारणं विकल्पेन नियमः अत्र प्रथमवाक्ये देवदत्तः प्रयोज्यकर्ता द्वितीयवाक्ये पिता प्रयोजककर्ता हृधातोः प्रयोगात् प्रयोजककर्तुः पितुः प्रेरणा क्रियां प्रति प्रयोज्यकर्तुः देवदत्तस्य कर्मत्वाभावे द्वितीया न भवति अपि तु तस्मिन् कर्तृत्वस्य सद्भावात् कर्तृकरणयोस्तृतीया इति तृतीयैव पूर्वोक्तप्रकारेण एव अत्रापि वैकल्पिकनियमः तृतीयवाक्येपि प्रयोजककर्ता पिता एव तत्र किं भवति तत्र हृधातोः प्रयोगात् प्रयोजककर्तुः तत्र पितुः प्रेरणक्रियां प्रति प्रयोज्यकर्ता कर्म भवति जलं तु कर्तुरीप्सिततमं कर्म इत्यनेन एव कर्मसंज्ञां प्राप्नोति ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण इति तत्र उक्तम् एतद्वयम् एतस्य विवरणं कृतवन्तः रैट् एतद् कृक्रोर् अन्यतरस्याम् इति किञ्चित् स्मर्तव्यम् अस्ति अस्माभिः वयम् अग्रे गच्छामः इदानीम् एकं सामान्यम् अत्र गति बुद्ध्यर्थ प्रत्यवसान इत्यादि किमपि नास्ति कृक्रोर् अन्यतरस्यामपि नास्ति एतत् किमपि नास्ति एकः सामान्यः प्रयोगः पश्यतु पाचकः ओदनं पचति रैट् पाचकः ओदनं पचति स्वामी पाचकेन ओदनं पाचयति सामान्य प्रयोगे कथं भवति इदानीम् एतेषां धातूनां प्रयोगे वैशिष्ट्यमस्ति अन्यत्र कर्तृत्वमेव भवति प्रयोजककर्ता प्रयोज्यकर्ता इत्येव भवति एतेषां धातूनां प्रयोगे गत्यर्थक बुद्ध्यर्थक प्रत्यवसानार्थक शब्दकर्मक अकर्मक धातूनां प्रयोगे किं भवति अन्यन्तकर्ता प्रयोज्यकर्ता तत्र पुनः किं भवति कर्म भवति अन्येषां धातूनां प्रयोगे इतरेषां धातूनां प्रयोगे कृक्रोरन्यतरस्यामपि अस्ति तदपि पार्श्वे स्थापयतु अन्येषां धातूनां प्रयोगे कः नियमः तत्र कर्मत्वं भवति वा कर्तृत्वं भवति वा इति प्रश्नः अन्यन्तकर्तुः ण्यन्ते तर्हि स्पष्टं तत्र किमस्ति पश्यन्तु भवन्तः पाचकः ओदनं पचति स्वामी पाचकेन ओदनं पाचयति राइट तत्र एवमस्ति अन्यन्तकर्ता तत्र ण्यन्ते कर्ता एव भवति प्रयोज्यकर्ता भवति पश्यतु अत्र प्रथमवाक्ये प्रयोज्यकर्ता पाचकः द्वितीयवाक्ये प्रयोज्यकर्ता स्वामी राइट
पाचकः प्रथमवाक्ये प्रयोज्यकर्ता, द्वितीयवाक्ये स्वामी प्रयोजककर्ता। तर्हि कर्तुः स्वामिनः, प्रयोज्यकर्ता स्वामी, तस्य स्वामिनः प्रेरणक्रियां पाचयति इति क्रियां प्रति प्रयोज्यकर्तुः पाचकस्य कर्मत्वं नास्ति, अत्र नास्ति। तत् केवलम् अयं नियमः गत्यर्थक, बुद्ध्यर्थक, प्रत्यवसानार्थक, शब्दकर्मक, अकर्मक धातूनां प्रयोगे अयं नियमः कर्मत्वं भवति, अन्यत्र कर्मत्वं नास्ति। नास्ति इति कृत्वा तत्र किं भवति, किन्तु प्रयोज्यकर्तरि पाचके कर्तृत्वस्य सद्भावात् कर्तृकरणयोः तृतीया इति तृतीया भवति। पश्यतु, अत्र तृतीया पाचकेन इति तृतीया भवति। इति सामान्यतः अन्येषां धातूनां प्रयोगे एवमेव कर्तर्थे एव कर्तरि एव भवति, कर्ता एव भवति तत्र इति तस्य किञ्चित् समन्वयं करोति। अग्रिमपुटे किञ्चित् समन्वयं कृत्वा भवतां पुस्तकेऽपि अस्ति, अत्र अयं विषयः भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, गतिबुद्धि इति सूत्रम् आरभ्य कृक्रोरन्यतरस्याम् इत्यन्तं तत्र किमस्ति सूत्रान्तं, ये धातवः परिगणय्य उक्ताः तेषां धातूनां प्रयोगे एव। तेषां धातूनां प्रयोगे इत्युक्ते केवलं धातवः न, तेषां धात्वर्थानाम्, अर्थात् गत्यर्थक सर्वेषां धातूनां प्रयोगे, बुद्ध्यर्थक सर्वेषां धातूनां प्रयोगे, अनन्तरं प्रत्यवसान भक्षणं भोजनं तादृश इति प्रयोज्यकर्ता कर्मसंज्ञां प्राप्नोति इति उक्तं तत्र। न अन्येषां धातूनां प्रयोगे अन्येषां धात्वर्थानां प्रयोजककर्तुः कर्मत्वं न भवति, केवलम् एतेषां धातूनां प्रयोगे एव भवति। अनन्तरं एतत् तस्य विवरणं। स्वामी पाचकेन ओदनं पाचयति इत्यत्र प्रयुक्तः पच धातुः परिगणितेषु न अन्तर्भूतः। पच धातु कुत्र नास्ति, न गत्यर्थक धातु अस्ति, न बुद्ध्यर्थक धातु अस्ति, न किमस्ति प्रत्यवसानार्थत्वं नास्ति, शब्दकर्मकत्वं नास्ति, अकर्मक धातु नास्ति, हृ धातु नास्ति, कृ धातु नास्ति, पच धातु कुत्रापि न अन्तर्भवति। तर्हि तस्य प्रयोगः, अतः प्रयोज्यकर्तुः पाचकस्य कर्मत्वं नास्ति, सामान्यनियमः एषः। पश्यतु, अतः द्वितीया अपि नास्ति, किन्तु कर्तृत्वस्य सद्भावात् तृतीया एव। पश्यतु, अपरमेकम् उदाहरणं पश्यतु। कर्मकरः कूपं खनति, कर्मकरः कूपं खनति इति अस्ति, खन धातु अस्ति। खन धातु खन विदारणे, खन धातु कुत्रापि नास्ति, पूर्वोक्त गणे कुत्रापि किं नास्ति, एषः धातुः नास्ति, खन धातु नास्ति। तेन कारणेन तस्य प्रयोगे कर्मत्वं न भवति। पश्यतु, अत्र स्वामी कर्मकरेण कूपं खानयति, प्रयोजकक्रिया खानयति इति प्रयोजकक्रिया। तर्हि स्वामी कर्मकरेण कूपं खानयति इत्यादावपि प्रयोज्यकर्तुः कर्मकरस्य कर्मत्वं नास्ति। खनधातोरपि परिगणितेषु अनन्तर्भूतत्वात्, परिगणितधातवः सन्ति खलु, गत्यर्थक बुद्ध्यर्थक, तत्र एतस्य अन्तर्भावः नास्ति। तेन कारणेन तत्रापि किं नास्ति, तत्रापि तस्य कर्मसंज्ञा नास्ति। अग्रे गच्छामः। महोदय, मम एकः प्रश्नः अस्ति। आम्, पाचकाः ओदनं पचन्ति, स्वामी पाचकैः ओदनं पाचयति पाचयन्ति। पाचयति स्वामी कर्ता, प्रयोजककर्ता, कर्तरि प्रयोगः। पाचयति इति प्रयोगः कर्तरि। कः कर्ता? प्रयोजककर्तरि। तस्य तदाधारेण तत्र किं भवति, तदाधारेण क्रियापदस्य वचनं भवति। स्वामी, स्वामिनः इति बहुवचनम् अस्ति चेत् पाचयन्ति इति भवति। सम्यक् महोदय। भवतः प्रश्नः योग्यः। हरिः इदानीम् एतस्य आगमनात् पूर्वम् अहं किञ्चित् अपरम् इदानीं पश्यतु, भवतां बोर् न भवति चेत् किञ्चित् इतोपि वदामि।
पश्यतु अत्र एक समस्या अस्ति, किञ्चित् कठिनमस्ति, अहम् आदौ एव वदामि। एतेषां प्रयोगाणां कर्मणि प्रयोगे कथं भवति? अत्रापि द्विकर्मकत्वमस्ति, रैट्? तर्हि कस्य, यदा वयम् अगथितं च इत्यत्र दृष्टवन्तः, अगथितं च इत्यत्र वयं दृष्टवन्तः न, प्रथम सेट् 12 धातूनाम् एवं प्रयोगः भवति, अनन्तरम् अपरधातूनां भिन्नप्रयोगः भवति 4 इति। तद्वत् अत्र कीदृशं भवति इति एकः प्रश्नः। यदा अहम् एकवारम् उपरि वदामि, पश्यतु। निचन्तस्य कर्मणि प्रयोगः इति कश्चन विषयः। 5 निमेषेषु विवरणं करिष्यामि। तत्र व्यवस्था का अस्ति? गतिबुद्ध्यातेः उदाहरणानां कर्तरि कर्मणि च व्यवस्था इत्थं वर्तते। पश्यतु, एवमस्ति एतस्य नियमः। पश्यतु, अत्र गुरुः छात्रं किं करोति इति अस्ति? श्लोकार्थं बोधयति इति अस्ति। तर्हि तत्र कर्मणि प्रयोगः कथं भवति इति, गुरुः इति तत्र समस्या नास्ति अस्माकं। गुरुः इति गुरुणा भवति, छात्रं भवति वा छात्रः भवति वा इति प्रश्नः। तत्र कर्मद्वयमस्ति, छात्रमपि कर्म, छात्रः अपि कर्म अस्ति, श्लोकार्थः अपि कर्म अस्ति। तर्हि कस्य कर्मणः तत्र भेदं भवति इति तत्र वैकल्पिकः नियमः। अर्थात् तत्र छात्रः अपि तत्र छात्राः इति कर्मणि अपि प्रयोगः भवितुमर्हति, अन्यत् प्रयोज्य कर्म अस्ति खलु तत् इदानीं, तर्हि तस्यापि भवितुमर्हति, अनन्तरं श्लोकार्थम् इत्यस्यापि भवितुमर्हति। तेन द्विधा रूपाणि भवन्ति। पश्यतु, गुरुणा छात्रः श्लोकार्थं बोध्यते इति भवति। तत्र तु बोध्यते इति प्रयोगः छात्रः इति तत्र प्रयुक्तः। गुरुणा छात्रं श्लोकार्थः बोध्यते, तत्र बोध्यते इति श्लोकार्थे प्रयुक्तः। तत्र उभयदापि तत्र प्रयोगः भवितुमर्हति। तत् कियत् पर्यन्तमस्ति? तत्र बुद्ध्यर्थकधातूनां प्रयोगे एकम्। एषः नियमः बुद्ध्यर्थकधातूनां प्रयोगे भवति, प्रत्यवसानार्थकधातूनां प्रयोगे अपि विकल्पनियमः, शब्दकर्मकाणां प्रयोगे अपि तत्र एवं नियमः। पश्यतु, द्वितीयं तु अस्ति प्रत्यवसानार्थस्य, माता शिशुम् ओदनं भोजयति। कर्मणि प्रयोगे कथं भवति? माता इति चिन्ता नास्ति, मात्रा इति उभयदापि प्रयोगः भवति। शिशुः ओदनं भोज्यते इत्यपि कर्तुं शक्यते, मात्रा शिशुम् ओदनः भोज्यते इत्यपि प्रयोक्तुं शक्यते। उभयदापि वैकल्पिकनियमः। अध्यापकः बालं वेदम् अध्यापयति, शब्दकर्मकधातु। अध्यापकेन बालः वेदम् अध्याप्यते इति एकः प्रयोगः, अध्यापकेन बालं वेदः अध्याप्यते इति द्वितीयः प्रयोगः। अयं वैकल्पिकः नियमः। चतुर्थम् उदाहरणं पश्यतु। पिता बालं विद्यालयं गमयति, गत्यर्थकधातुः अस्ति। तत्र क्लियर् नियमः अस्ति, यः ण्यन्ते कर्म भवति खलु प्रयोज्य कर्म, तस्यैव तत्र प्रथमः भवति। पश्यतु, पित्रा बालः विद्यालयं गम्यते, पित्रा बालं विद्यालयः गम्यते इति प्रयोगः न भवति। पित्रा बालः विद्यालयं नयति गम्यते इति प्रयोगः न भवति। तत्र तु नियमः अस्ति, तत्र बालः इति प्रयोज्य कर्ता कर्म भवति इति प्रयोज्य कर्म एव प्रथमा भवति। पश्यतु, अपरं महोदय, मम एकः प्रश्नः अस्ति। यदा बालः स्थिरः अस्ति, हनुमान् पर्वतम् उद्घाटयति खलु, तदा पिता विद्यालयम् उद्घाट्य बालस्य समीपे आनयति इत्यर्थे वक्तुं शक्यते खलु? कथं वाक्यं वदतु? पित्रा बालं विद्यालयः
गम्यते न न शक्यते। गत्यर्थकधातूनां प्रयोगे तथा प्रयोगः न भवति, तादृश शाब्दबोधः न भवति। नियमः एषः, सम्यक् महोदय। नियमः अस्ति, न शक्यते, न शक्यते तत्र तथा। तस्य कृते नियमः अस्ति, तदहं नियममपि अन्ते अन्ते दर्शयामि। तत्र प्रमाणमस्ति, तस्य प्रमाणं दर्शयामि अहं। प्रथमं प्रक्रियां उदाहरणानि दर्शयित्वा नियमान् दर्शयामि इति चिन्तितवान्। अहं दर्शयामि, चिन्ता मा करोतु, न शक्यते। अग्रे गच्छामः। तरुणः वृद्धम् उपवेशयति, अकर्मकक्रिया। तरुणः वृद्धम् उपवेशयति, तत्र एवमेव भवति, वृद्धः उपवेश्यते इति भवति। गुरुः विद्यार्थिनं पद्यार्थं जल्पयति, शब्दकर्मकधातु। शब्दकर्मकधातोः एवमस्ति, तत्र गुरुणा विद्यार्थी पद्यार्थं जल्प्यते इति प्रयोगः। पुनः पिता शिशुं शुकं दर्शयति, तत्रापि एवमेवमस्ति, पिता शिशुः शुकं दर्श्यते इति सामान्यप्रयोगः। एते सर्वे, एतत् पूर्व अन्तर्भूतः विषयः नास्ति। पिता तत्र शिशुं शुकं दर्शयति इत्यत्र पूर्वोक्त तत्र किमपि नास्ति तत्र, तेन कारणेन तत्र तु कथं प्रयोगः, पिता शिशुः शुकं दर्श्यते। स्वामी देवदत्तं कटं कारयति, सामान्य नियमः तत्र, स्वामी देवदत्तं कटं कारयति। तत्र कथं भवति, स्वामिना देवदत्तः कटं कार्यते, स्वामी भृत्यं घटं हारयति, स्वामिना भृत्यः घटं हार्यते इति। सामान्यप्रयोगेषु यः अन्यन्तकर्ता भवति सः ण्यन्ते कर्म भवति, तस्मिन् कर्मणि एव क्रियापदस्य प्रयोगः भवति। तेन कारणेन तत्र सर्वत्र प्रथमा। यदा दर्श्यते इति प्रयोगः कर्मणि प्रयोगः, कस्मिन् कर्मणि प्रयुक्तः, शिशुः इति प्रयोज्यकर्मणि। तस्मात् शिशुः इत्यस्य प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमा विभक्ति इति एतस्य कर्तरिकर्मणि नियमः। एतस्य कर्तरिकर्मणि नियमः एवमस्ति। पश्यतु, एतस्य विवरणं तत्र दत्तमस्ति। एतस्य विवरणं भवन्तः पश्यन्तु, कथं नियमः भवति इति तत्र स्पष्टता भवति। अत्र बुद्ध्यर्थकस्य भक्षार्थकस्य शब्दकर्मकाणां च प्रयोगे प्रयोज्ये कर्मणि प्रधानकर्मणि वा लकारः, अर्थात् विकल्पेन लकारः भवति, विकल्पेन तत्र लकारः भवति इति प्रयोगः, इति तस्य नियमः। तदनन्तरं पुनः अपरं तु किमस्ति, त्रीन् एतान् विहाय, नाम बुद्ध्यर्थकधातु, पक्षार्थकधातु, शब्दकर्मकधातु, एतान् विहाय अन्येषां प्रयोज्ये कर्मणि लकारः, प्रयोज्यकर्मणि लकारः भवति। राइट? अन्यन्तावस्थायां यः कर्ता स एव ण्यन्तावस्थायां प्रयोज्यकर्म भवति। एतदपि वयं जानीमः, अन्यन्तप्रयोगे यः कर्ता भवति सः ण्यन्तप्रयोगे कर्म भवति, तस्य कर्मणः नाम अस्ति प्रयोज्यकर्म इति। यदा वयम् अगधितं च इति सूत्रं पठितवन्तः, तत्र प्रधानकर्म अनन्तरम् अप्रधानकर्म इति कृतवन्तः, गौणकर्म इति कृतवन्तः। तद्वत् अत्र यद् कर्म भवति तस्य नाम अस्ति प्रयोज्यकर्म भवति। यथा छात्रः श्लोकार्थं बोधति, यदा छात्रः श्लोकार्थं बोधति, तत्र किमस्ति उदाहरणं, गुरुः छात्रं श्लोकार्थं बोधयति। अत्र द्वितीयवाक्ये छात्रः प्रयोज्यकर्म, द्वितीयवाक्ये छात्रः प्रयोज्यकर्म। एवम् अन्यत्र ऊह्यम्, एवम् अन्यत्र ऊह्यम्। विस्तरस्तु गतिबुद्धिप्रत्यवसानसूत्रव्याख्याने द्रष्टव्यः इति। इदं वचनम् अत्र प्रमाणं किमस्ति तद् भवन्तः एतस्य वचनस्य स्मरणं करोति तर्हि स्मरणे सर्वदा भवति। किमस्ति, बुद्धिपक्षार्थयो शब्दकर्मणां च निजेच्छया, निजेच्छया इत्युक्ते स्वेच्छया कुत्रापि कर्तुं शक्नोति भवन्तः, इत्युक्ते वैकल्पिकनियमः। निजेच्छया इत्युक्ते अस्मदिच्छा। तत्र प्रयोज्यकर्मण्यन्येषां
ण्यन्तानां लादयोमताः इति प्रयोज्यकर्मण्य अन्येषां प्रयोज्यकर्मणि ण्यन्तानां लादयः मताः ण्यन्तप्रयोग ण्यन्तानां तत्र लादयः मताः इति पूर्वोक्तप्रकारेण तत्र ण्यन्तानामेव तत्र प्रयोगः भवति अन्यन्तानां न भवति ण्यन्ते अन्यन्तप्रयोगः ण्यन्ते यद् भवति तस्य लादयः भवति लादयः इति लकारः प्रयुज्यते कर्तरि कर्मणि इति एकः प्रश्नः अस्ति महोदय। अस्तु पूर्व स्लाइड् पूर्व वदतु पृच्छतु न एकं वाक्यम् अस्ति शब्दार्थे लोडिंग वदतु जल्पयति जल्पयति गुरुः विद्यार्थी इयरफोन स्थापयामि बहु वृष्टिः आरब्धा महती ध्वनिः गुरुः विद्यार्थिनं पद्यार्थं जल्पयति जल्पति प्रभृतीनाम् उपसंख्यानं तत्र द्विधा भवति सत्यं सत्यं तत्र एकमेव दत्तमस्ति एकमेव दत्तमस्ति उभयतापि भवति जल्पति प्रभृतीनां तत्र अस्ति जल्पति प्रभृतीनाम् उपसंख्यानम् इति नियमानुसारं तत्र भवति तत्र न न न न क्षम्यतां जल्पति प्रभृतीनाम् उपसंख्यानम् इत्यत्र न तु तत्र एषः अर्थः बुद्ध्यर्थः नास्ति अनन्तरं भोजनार्थः नास्ति शब्दकर्मकत्वं नास्ति तत्र विशेषनियमः जल्पति प्रभृतीनाम् उपसंख्यानमिति विशेषतया वार्तिकेन कृतमस्ति तद् अत्र न अन्तर्भवति तेन कारणेन तत्र एक एव प्रयोगः एकक्षणं कृपया एकं महती वृष्टिः प्रचलति अहं डोर् क्लोस् कृतवान् अन्यथा अहं किमपि श्रोतुं न शक्नोमि भवन्तः यद् वदन्ति अतिवृष्टिः चलति यदि तावत्पर्यन्तं विद्युत् गच्छति तावत्पर्यन्तं वदामि अस्तु तर्हि एषः विषयः स्पष्टः जातः इति मन्ये वयम् अग्रे गच्छामः इदानीम् इत्युक्ते केशव महोदय भवतः संशयः तु अहं चिन्तयामि सः विषयः समाप्तः इति मन्ये समाप्तः एतावदेव अस्ति धन्यवादः तत्र इदानीं वयं पुनः प्रकृतम् अनुसरामः अस्माकं पूर्वतनविषयः एकक्षणम् जानामि कवि एकक्षणम् एव
Right. Right. इतः पुनः वयम् अग्रे गच्छामः। इदानीं एतद् वयं पूर्वं दृष्टवन्तः एतत् स्लैड् अग्रे एतद् अभवत्। इदानीम् अपरः कश्चन विषयः इतोपि एकः कर्मकारक विधानविषयः अस्ति। तस्मिन् विषये वयम् इदानीं पश्यामः। एतद् अन्तिमतरी इदानीं वयं दृष्टवन्तः किं किम् अस्ति कर्तुरीप्सितं कर्म तथा युक्तं च अनीप्सितम् अकथितं च गतिबुद्धिप्रत्यवसानार्थक शब्दकर्म अकर्मकाणाम् अनिकर्तासनाः कृक्रोर् अन्यतरस्याम् एतावन्ति सूत्राणि वयम् इदानीं दृष्टवन्तः। इदानीम् अग्रिमः विषयः हरिः वैकुण्ठम् अधिशेते इति प्रयोगः। अध्यापकः विद्यालयम् अधितिष्ठति इति प्रयोगः। छात्रः छात्रावासम् अध्यास्ते इति प्रयोगः। अत्र त्रयाणामपि प्रयोगाणाम् एकवैशिष्ट्यमस्ति क्रियापदस्य त्रिषु प्रयोगेषु अपि अधि इति उपसर्गः अस्ति। अधिशेते अधिपूर्वक शी धातु, अधितिष्ठति अधिपूर्वक स्था धातु, अध्यास्ते अधिपूर्वक आस धातु। अनन्तरं तत्र अधिशेदे इत्यत्र वैकुण्ठम् इति वस्तुतः अधिकरणमस्ति। यदा कोऽपि निवसति अधिशेदे इत्युक्ते निवसति इत्यर्थः। सर्वं निवसति इत्यर्थे एव प्रयोगः। अधिशेदे अधितिष्ठति अध्यास्ते इति सामान्यतः निवसति तिष्ठति इति। तत्र सर्वत्र वैकुण्ठमिति अधिकरणमस्ति निवासस्य। अधितिष्ठति इत्यस्य विद्यालयः अधिकरणमस्ति। अध्यास्ते इत्यत्र छात्रावासः तस्य अधिकरणमस्ति, आधारः अस्ति। परन्तु एतेषां धातूनां प्रयोगे अधिपूर्वक शी धातोः प्रयोगे अधिपूर्वक स्था धातोः प्रयोगे अधिपूर्वक आस धातोः प्रयोगे च किं भवति अधिकरणस्य कर्मसंज्ञा भवति इति विशेषनियमः। अधिशींस्तासां कर्म इति तत्र सूत्रमस्ति। तत्र किं सूत्रमस्ति तत्र नकारः उक्तः अधिशींस्तासां इति अस्ति। अधिशींस्तासां कर्म इति तत्र सूत्रमस्ति। अत्र एकः नकारः लुप्तः तन्मध्ये एवमस्ति। अधिशींस्तासां कर्म इति अस्ति। तत्र पश्यतु अधिशींस्तासां कर्म इति नियमः। अधिशींस्तासां कर्म इत्यत्र अधिपूर्वाणां तत्र अधिपूर्वाणां येषाम् आधारः कर्म स्यात्। अति इति उपसर्गपूर्वक तत्र कथमस्ति अधि इति उपसर्गपूर्वस्य केषां केषां धातूनां शीङ् धातोः आस धातोश्च स्था धातोः आस धातोश्च आधारः कर्मसंज्ञां प्राप्नोति इति पाणिनेः तत्र सूत्रमस्ति। पाणिनेः तत्र एकक्षणं दर्शयति। तत्र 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 सूत्रमस्ति। जस्ट् वन् सेकेण्ड्। तत्र अहं केवलं अष्टाध्यायी.com मध्ये तत् दर्शयितुं प्रयासं कुर्वन् अस्मि। पश्यामः यदा तत्र अतिशींस्तासां कर्म इति तत्र सूत्रं भवति। एतदेव सूत्रमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु अतिशींस्तासां कर्म इति तत्र पश्यतु। तत्र काशिकायां तत्र अस्ति। तत्र अधिपूर्वाणां शीङ् अधिपूर्वाणां शीङ् स्था आसीत् इत्यनेन यः तत्कारकं कर्मसंज्ञं भवति इति अस्ति। तत्र एवमस्ति। अधिकरणं तत्र आधारः यः भवति, आधारः वस्तुतः अधिकरणं भवितुमर्हति। आधारः सप्तम्यधिकरणे इति अस्ति। आधारो अधिकरणम् इति नियमः। आधारो अधिकरणं वयं पूर्वं दृष्टवन्तः। आधारः अधिकरणसंज्ञकं भवति।
परन्तु अत्र आधारस्य अधिकरणसंज्ञा नास्ति, कर्मसंज्ञा भवति। कर्मसंज्ञा भवति चेत् तत्र कर्मणि द्वितीया इति द्वितीया विभक्ति भवति। तदेव अधिपूर्वाणाम् येषाम् आधारः कर्म स्यात् इति इदं तत्र सूत्रमस्ति। अस्तु, अग्रे गच्छामः। पश्यतु, हरिः वैकुण्ठम् अधिशेते, तस्य विवरणं क्रियते अत्र। अत्र अधि इति उपसर्गपूर्वकः शीङ् धातुः प्रयुक्तः। मया उक्तं तत् किमस्ति, अधि इति उपसर्गपूर्वकः शीङ् धातुः प्रयुक्तः अधिशेते इति। शयनानुकूलव्यापारः, तत्र कथमस्ति, शयनानुकूलव्यापारः अधिशेते इत्यस्य अर्थः स्पष्टं। शयनानुकूलव्यापारः, व्यापारः फलं, धात्वर्थः स्मरन्तु। हरिः अत्र कर्ता, कर्तृद्वारा शयनानुकूलव्यापारस्य आधारः वैकुण्ठः, राइट? शयनस्य आधारः वैकुण्ठः, अतः अधिकरणसंज्ञा प्राप्ता वैकुण्ठस्य। स्पष्टं, तत्र अधिकरणसंज्ञा भवति, कारणम् आधारः अस्ति, आधारो अधिकरणं। तर्हि तत्र किं भवति, तत्र ताम् अधिकरणसंज्ञां निषिध्य प्रकृतसूत्रेण, प्रकृतसूत्रेण इत्युक्ते अतिशींस्तासां कर्म इति सूत्रेण तत्र किं भवति, कर्मसंज्ञा विधीयते। अतः वैकुण्ठशब्दात् द्वितीया भवति, कर्मणि द्वितीया इति सूत्रेण तत्र किं भवति इति सूत्रेण द्वितीया विभक्ति भवति। तस्मादेव तत्र वैकुण्ठम् इति द्वितीया। पश्यतु, अपरं द्वितीयम् उदाहरणम्। अध्यापकः विद्यालयम् अधितिष्ठति इति अस्ति। अत्र अधि इति उपसर्गपूर्वकः स्थाधातुः प्रयुक्तः, तत्र अधितिष्ठति इति। अत्र स्थित्यनुकूलव्यापारः, अधितिष्ठति इत्युक्ते तस्य व्यापारः कः, स्थित्यनुकूलः व्यापारः। स्थितिः अस्ति खलु, अधितिष्ठति स्थितिः अस्ति, स्थित्यनुकूलः व्यापारः इत्यस्य अर्थः। अध्यापकः अत्र कर्ता, कर्तृद्वारा स्थित्यनुकूलव्यापारस्य आधारः विद्यालयः। अत्र आधारः विद्यालयः अस्ति, आधारः विद्यालयः। तर्हि तत्र किं भवति, अतः अधिकरणसंज्ञा प्राप्ता, आधारो अधिकरणम्, अधिकरणसंज्ञा प्राप्ता। तत्र किं भवति, ताम् अधिकरणसंज्ञां निषिध्य किं भवति, प्रकृतसूत्रेण तत्र किं भवति, कर्मसंज्ञा विधीयते। अतः विद्यालयशब्दात् द्वितीया, कर्मणि द्वितीया इति सूत्रेण इति तत्र नियमः। छात्रः छात्रावासम् अध्यास्ते, समानमेव अस्ति, तत्रापि समानमेव अस्ति। तत्र छात्रः छात्रावासम् अध्यास्ते, अत्र अधि इत्युपसर्गपूर्वकः आस धातुः प्रयुक्तः अध्यास्ते इति। स्थित्यनुकूलव्यापारः अध्यास्ते इत्यस्य अर्थः स्थित्यनुकूलव्यापारः एव। छात्रः अत्र कर्ता, कर्तृद्वारा तत्र स्थित्यनुकूलव्यापारस्य आधारः छात्रावासः। तर्हि छात्रावासस्य अधिकरणसंज्ञा भवितुम् अर्हति, कारणं सः आधारः, अतः अधिकरणसंज्ञा प्राप्ता छात्रावासस्य। ताम् अधिकरणसंज्ञां निषिध्य प्रकृतसूत्रेण कर्मसंज्ञा विधीयते। अतः छात्रावासशब्दात् द्वितीया, कर्मणि द्वितीया इति सूत्रेण इति त्रयाणामपि उदाहरणानां तत्र समन्वयः कृतः इति तावान् विषयः। तर्हि सूत्रस्मरणं कर्तव्यम्, अधिशींस्तासां कर्म इति अस्ति। सामान्यप्रयोगेषु नित्यव्यवहारे एतादृशधातूनां प्रयोगः न भवति। अधितिष्ठति वा, अध्यास्ते वा इत्यादि प्रयोगान् वयं न कुर्मः, परन्तु यत्र प्रौढभाषा भवति, यदा स्टेज परफॉर्मेंस भवति, कुत्रचित् कार्यक्रमस्य सञ्चालनं भवति इत्यादि सन्दर्भेषु एतादृश प्रयोगाः भवन्ति एव। सामान्यतः व्यवहारे तु न भवति, सः तत्र अधिषेधे इत्यादि प्रयोगः न भवति। एतत् किञ्चित् आलङ्कारिकप्रयोगः, प्रौढप्रयोगः, राइट?
पश्यतु अत्रापि एकम् उदाहरणमस्ति। तत्र किमस्ति, बालः सन्मार्गम् अभिनिवेशते इति अस्ति। बालः सन्मार्गम् अभिनिवेशते, कश्चन बालः सन्मार्गं प्रति गच्छति, उत्तममार्गं प्रति गच्छति। तर्हि अत्रापि एवमस्ति, पश्यतु अभिनिविशश्च इति एकं सूत्रं। किं सूत्रमस्ति? अभिनिविशश्च, चकारग्रहणेन अत्रापि एवमस्ति, अभि उपसर्गपूर्वक नि उपसर्गपूर्वक तदेव इत्येतत् सङ्घातपूर्वस्य, तत्र किमस्ति, इत्येतत् सङ्घातपूर्वस्य विशतेः आधारः कर्मस्य विशुधातु, तत्र विशुधातुः अस्ति। अभि इत्येकः उपसर्गः, नि इति अपरः उपसर्गः। अभि नि इति उपसर्गद्वयपूर्वकस्य, अभि प्लस नि इत्येव विवक्षितं, न तु नि प्लस अभि, तत्र विपरीतं न भवति, अभि नि इत्येव भवति। तत्र उपसर्गयोः पोसिशन् महत्वपूर्णमस्ति, क्रमः। प्रथमम् अभि, तदनन्तरं नि। यदा द्वयम् इति वयं वदामः चेत् नि पूर्वं भवति, अनन्तरम् अभि अनन्तरं भवति चेत् न भवति। न्यभिविशत् इति भवति चेत् न भवति, अभिनिविशत् इत्यत्रैव भवति। तदेव तत्र न तु नि अभि इति विशधातोः आधारः कर्मसंज्ञां प्राप्नोति इति अभिनिविशश्च इत्यपि एकः नियमः। पश्यतु, बालः सन्मार्गम् अभिनिविशते इति पश्यतु। बालः सन्मार्गम् अभिनिविशते इत्यत्र तत्र समन्वयं करोति। अत्र अभि नि इति उपसर्गद्वयपूर्वकः विशधातुः प्रयुक्तः अभिनिविशते इति प्रयोगः। तत्र किमस्ति, आग्रहानुकूलव्यापारः अभिनिविशते इत्यस्य अर्थः। अभिनिविशति, अभिनिवेशः। अभिनिवेशः इत्युक्ते कः अर्थः? तस्य तस्मिन् विषये अभिनिवेशः अस्ति इत्युक्ते कः अर्थः तस्य? तस्य किमस्ति? आग्रहानुकूलव्यापारः, तस्य आग्रहः अस्ति तस्मिन् विषये इति आग्रहानुकूलव्यापारः इति। बालः अत्र कर्ता, कर्तृद्वारा आग्रहानुकूलव्यापारस्य आधारः सन्मार्गः, रैट्? सन्मार्गः अत्र आधारः। आधारः भवति चेत् किं भवति? अतः अधिकरणसंज्ञा प्राप्ता सन्मार्गस्य, तस्य सन्मार्गस्य अधिकरणसंज्ञा भवति। ताम् अधिकरणसंज्ञां निषिध्य प्रकृतसूत्रेण किं भवति? कर्मसंज्ञा विधीयते, कर्मसंज्ञा विधीयते। अतः सन्मार्गस्य किं भवति? अतः सन्मार्गशब्दात् द्वितीया कर्मणि द्वितीया इति सूत्रेण। तत्र पश्यतु, पापे अभिनिवेशः, कल्याणे अभिनिवेशः। तत्र कुत्रचित् अयं नियमः, प्रयोगः अस्ति। तर्हि भवन्तः कदाचित् श्रुतवन्तः स्युः, पापे अभिनिवेशः, कल्याणे अभिनिवेशः इत्यादि प्रयोगाः अपि लोके सन्ति। कारण श्वः भवन्तः कुत्रापि तादृशं श्रुत्वा पुनः अरे अत्र नियमः अस्ति खलु अभिनिवेशश्च इति नियमानुसारं पापम् अभिनिवेशः, कल्याणे अभिनिवेशः इति प्रयोगः कथं भवति इति पृच्छति चेत् तस्य उत्तरमस्ति, तादृशप्रयोगेषु द्वितीया न भवति। तत्र किं कारणं? तत्र इदं कारणम्, अभिनिवेशश्च इत्यत्र पूर्वसूत्रात् अन्यतरस्याम् इति अनुवृत्य तत्र किं करोति? अभिनिवेशश्च अनुवृत्य व्यवस्थित विभाषां च आश्रित्य क्वचित् न इति व्यवस्था कृता व्याख्यानकारैः इति उक्तम्। प्रयोगः अस्ति, परन्तु तत्र नियमः तथा न दृश्यते। तेन कारणेन केचन व्याख्यानेन नियमान् कुर्वन्ति। व्याख्यानतो विशेषप्रतिपत्ति इति नियमः। अर्थात् कुत्रचित् पण्डिताः आचार्याः किं कुर्वन्ति? विशेषव्याख्यानं दत्त्वा तस्य रक्षणं करोति। कथम्? अभिनिवेशश्च इति सूत्रे अन्यतरस्यामिति वैकल्पिकनियमम् आनयामः वयम्। अनन्तरं कुत्रचित् विकल्पः भवति, कुत्रचित् विकल्पः न भवति इति। तत्र अभिनिवेशः, बालः सन्मार्गम् अभिनिविशति इत्यत्र विकल्पः नास्ति,
तत्र तु तथा एव व्यवस्थितविभाषा इत्युक्ते कुत्रचित् भवति कुत्रचित् न भवति, अर्थात् एकमेव रूपं भवति। यदा बालः सन्मार्गम् अभिनिविशते इत्यत्र विकल्पविधिः नास्ति, पापे अभिनिवेशः इत्यत्रापि विकल्पविधिः नास्ति, पापम् अभिनिवेशः इत्यपि न भवति। तादृशी विभाषा व्यवस्थितविभाषा इत्युच्यते। यदा वयं विभाषा इत्युक्ते स्वेच्छा भवति, निजेच्छा भवति, व्यवस्थितविभाषायां निजेच्छा न भवति। व्यवस्थितविभाषा इत्युक्ते किं भवति? अस्मिन् प्रयोगे एवमस्ति, तस्मिन् प्रयोगे एवमस्ति इति व्यवस्था अस्ति। तादृशविकल्पः व्यवस्थितविभाषा इत्युच्यते। विभाषा इत्युक्ते विकल्पः। इदानीं पुनः अवगतं स्यात्। तर्हि विकल्प कामन् विकल्पविधिः इत्युक्ते निजेच्छा, स्वेच्छा। भवन्तः एवमपि प्रयोक्तुं शक्नुवन्ति, एवमपि प्रयोक्तुं शक्नुवन्ति, परन्तु व्यवस्थितविभाषायां तथा न भवति। एतादृशप्रयोगः एवं भवति, एतादृशः प्रयोगः एवं भवति इति तत्र नियमः भवति। सा विभाषा व्यवस्थितविभाषा इत्युच्यते। तर्हि तत्र बालः सन्मार्गम् अभिनिविशते इत्यत्र द्वितीया भवति, कर्मसंज्ञा भवति। पापे अभिनिवेशः, कल्याणे अभिनिवेशः इत्यत्र कर्मसंज्ञा न भवति, तत्र तु अधिकरणसंज्ञा एव भवति आधारः इति। तत्र अन्यतरस्यामिति पूर्वसूत्रात् अनुवर्तनं कृत्वा तत्र एवं नियमः कृतः अस्ति। तत्र किं सूत्रमस्ति अहं दर्शयामि एकवारं। सूत्रमस्ति किम्? अभिनिवेशः। एवमस्ति, अभिनिविशश्च इति सूत्रमस्ति। अभिनिविशश्च इति सूत्रं तत्र प्रथमाध्यायस्य चतुर्थपादस्य 47 सूत्रमस्ति अभिनिविशश्च। आचार्यः किं वदति? एतस्मात् पूर्वम् एकं सूत्रमस्ति, अधिशिङ्क्तासां कर्म न हृक्रोरन्यतरस्याम् इति। तत्र एकं पूर्वसूत्रात् किञ्चित् एवं स्वीकृत्य वयं कुर्मः इति एतेषां मतं। तर्हि तत्र वस्तुतः एक परिहारः अस्ति एषः, अन्यत् किमपि तत्र नास्ति। अन्यतरस्याम् इति अनुवृत्य पूर्वसूत्रात् इति पूर्वं यदा तत्र हृक्रोरन्यतरस्याम् इति सूत्रम् आगतमस्ति, हृक्रोरन्यतरस्यात् सूत्रात् तादृशप्रयोगः मण्डूकप्लुति इति उच्यते। तद् स्वीकृत्य तत्र एवं कर्तुं शक्यते इति केचन पण्डिताः तत्र तस्य व्याख्यानं दत्तवन्तः। तदेव अत्र विवृतम् अस्ति। तेन इदानीं किञ्चित् अन्य उदाहरणानि अपि पश्यतु। एतावदेव एतस्य विवरणमस्ति। इतोपि एकमस्ति, इतोपि एक नियमः अस्ति, अन्तिमनियमः कर्मसंज्ञाविधायकम् अन्तिमं सूत्रमस्ति, उपान्वध्याङ्वसः इति अस्ति। पश्यतु, उदाहरणं, बहवः नगरम् अधिवसन्ति, बालः गृहम् आवसति इति। तत्र प्रथमम् उभयत्रापि वसुधातु, वसुधातु। तत्र अधिवसन्ति आवसति इति प्रयोगः अस्ति। तत्र किं किमस्ति? बहवः नगरम् अधिवसन्ति, बालः गृहम् आवसति इति उदाहरणद्वयं दत्तं। तत्र एवमस्ति, उपान्वध्याङ्वसः इति तत्र सूत्रं मुद्रितं, तत्र दोषः जातः। उपान्वध्याङ्वसः इति अस्ति। एकक्षणं तत्र पूर्णसूत्रम् अहं करिष्यामि। उपान्वध्याङ्वसः एवमस्ति, ङकारः अपि अस्ति तन्मध्ये, ङकारः अपि अस्ति, पुनः तत्र वकारः अपि अस्ति। अध्याङ् वसः, रैट्, एवमस्ति सूत्रं। तत्र उपान्वध्याङ्वसः इति तत्र सूत्रमस्ति। यदा मम ध्याने नासीत् मुद्रणकाले। पश्यतु,
तत्र एवं नियमः अस्ति। तत्र किमस्ति उपसर्गपूर्वकस्य अनु उपसर्गपूर्वकस्य अधि उपसर्गपूर्वकस्य अनन्तरम् आ उपसर्गपूर्वकस्य च वसधातोः तत्र आधारः कर्म स्यात्। आह नहि आ इत्येव अस्ति। आ उपसर्गपूर्वकस्य इति अस्ति। आ उपसर्गपूर्वकस्य इति अस्ति। एतेषां प्रयोगे तत्र किं भवति? आधारः कर्मसंज्ञः स्यात् इति तत्र एवम् अस्ति। बहवः नगरम् अधिवसन्ति। अत्र पश्यतु, अत्र अधि उपसर्गपूर्वकस्य वसधातोः प्रयोगः कृतः। वासानुकूलव्यापारः अधिवसति इत्यस्य आशयः अर्थः। बहवः अत्र वाक्ये कर्तारः। कर्तृद्वारा वासानुकूलव्यापारस्य आधारः नगरम्। अतः अत्र नगरस्य वस्तुतः अधिकरणसंज्ञा प्राप्ता। ताम् अधिकरणसंज्ञां निषिध्य प्रकृतसूत्रेण कर्मसंज्ञा विधीयते। अतः नगरशब्दात् द्वितीया कर्मणि द्वितीया इति सूत्रेण। पूर्वोक्तनियमः समानं। तत्र किमस्ति? वसधातोः प्रयोगे अयं नियमः। उप अनु अधि अ चतुर्णाम् उपसर्गाणां प्रयोगे, चतुर्भिः उपसर्गैः सह वसधातोः प्रयोगः भवति चेत् तत्र किं भवति? आधारकर्म इत्युच्यते। एतस्य आधारस्य अधिकरणसंज्ञां निषिध्य अत्र कर्म भवति। आधारकर्म इति गौणकर्म, न्यन्तकर्म, इदानीम् एषः आधारकर्म अर्थात् अधिशिंस्तासां कर्म इत्यारभ्य यदुच्यते तत्सर्वम् आधारकर्म। बालः गृहम् आवसति, समाननियमः। भवन्तः जानन्ति, एतस्य विवरणं भवन्तः स्वयमपि तत्र पठितुं शक्नुवन्ति। तत्र वासं करोति इत्यर्थक धातोः योगे कर्मसंज्ञा करोति प्रयोगे तु कर्मसंज्ञा। तत्र एवमस्ति, बालः गृहम् अनुवसति, बालिका गृहम् उपवसति इति प्रयोगोऽपि। एतदेकवारं पश्यतु, एवमेवं प्रयोगः भवति। इत्यर्थद्वयमस्ति। तत्र वासं करोति इत्यर्थक धातोः योगे कर्मसंज्ञा। एवं अभुक्त्यर्थस्य न इति तद् किञ्चित् पार्श्वे स्थापयामः। तत्रापि किञ्चित् यदा उपवासति इत्यस्य अर्थद्वयमस्ति। उपवसति इति निवासं करोति इत्यर्थः अपि अस्ति। उपवसति इत्यर्थः अभुक्त्यर्थेपि उपवासः। उपवसति, मम उपवासः अस्ति अद्य इति वदति। मम उपवासः भवति इत्युक्ते तत्र तस्य कः अर्थः? तत्र निवसति इत्यर्थः नास्ति। उपवासः इत्युक्ते अभुक्तिं दर्शयति। यदा कोऽपि गृहम् आगच्छति, किञ्चित् भोजनं दत्त्वा, तर्हि सः वदति, अरे अद्य मम उपवासः अस्ति। स्पष्टः अस्ति, उपवासः अस्ति इत्युक्ते अहम् अभुक्तिं तत्र दर्शयति। तर्हि तादृशप्रयोगे किं नास्ति? तादृशप्रयोगे आधारस्य अधिकरणसंज्ञा एव भवति। यदा वने उपवसति इति प्रयोगः, वने उपवसति, वने उपवसति इत्यस्य वने निवसति इत्यर्थः नास्ति। वने उपवसति इत्युक्ते कश्चन वनं गत्वा तत्र उपवासं करोति इत्यर्थः। भोजनादिकं त्यक्त्वा उपवासं करोति इत्यर्थः। वने उपवसति तस्य वार्तिकमस्ति अभुक्त्यर्थस्य न, अर्थात् अधिकरणस्य कर्मसंज्ञा न भवति। तर्हि तत्र वनम् अधिकरणम्, आधारो अधिकरणम् इति अधिकरणसंज्ञा एव भवति। तत्र वने उपवसति इति, अरण्ये उपवासं करोति इति द्वितीय कर्मकारकविधायकानि सूत्राणि अत्र समाप्तानि। वयम् एकवारं पुनस्मरणं कुर्मः, तेन वयम् एतत् समापयामः। तत्र पश्यतु, इदानीं किं किं दृष्टवन्तः? तत्र अभिनिविशश्च इति वयं दृष्टवन्तः। उपान्वध्याङ्वसः, इदानीम् इतः पृष्ठतः गच्छामः वयम्। उपान्वध्याङ्वसः, तदनन्तरं किं पठितवन्तः? अभिनिविशश्च, एतत् सर्वम् आधारकर्म। अधिशिंस्तासां कर्म, एतत् सर्वम् आधारकर्म। एतत् आवश्यकता नास्ति। एतत् वयं पश्यामः। कर्तुरीप्सिततमं कर्म इति प्रथमं सूत्रं वयं पठितवन्तः। कर्तुरीप्सिततमं कर्म इति एतत् सूत्रम् इतः आरम्भः। कर्तुरीप्सिततमं कर्म, तदनन्तरं पुनः तथा युक्तं च अनीप्सितं, तदनन्तरं पुनः किमस्ति? अकथितं च, तदनन्तरं पुनः गतिबुद्धिप्रत्यवसानार्थ इति सूत्रं,
तदनन्तरं पुनः हृक्रोरन्यतरस्याम् इति भवति, एतावत् भवति। तदनन्तरं पुनः अन्यत् किञ्चित् प्रकरणं भिन्नमस्ति इति अतिशिङ्स्तासां कर्म, अनन्तरम् उपान्नध्याङ्वसः, अनन्तरम् अभिनिवेशश्च इति एतावन्ति कर्मसंज्ञाविधायकानि सूत्राणि सन्ति। तेन सर्वेषामपि द्वितीयाविभवविधायकसूत्रम् एकमेव अस्ति। तर्हि कर्मणि द्वितीया। क्षम्यतां, मम 5 निमेषाः अधिकः मया स्वीकृतः, परन्तु तद् एक प्रकरणं समाप्तं भवति। एतेन कारकद्वितीया इति विषयः अत्र समाप्तः। इदानीम् उपपदद्वितीया इति विषयं वयम् अग्रिमे वर्गे वयं तस्य चर्चां कुर्मः। उपपदद्वितीया, कारकद्वितीया समाप्ता। धन्यवादः महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः महोदय। धन्यवादः।